अथ षष्ठः सर्गः राजवर्णना। तस्यां पुर्यामयोध्यायां वेदवित्सर्वसङ्ग्रहः दीर्घदर्शी महातेजाः पौरजानपदप्रियः इक्ष्वाको नामतिरथो यज्वा धर्मरतो वशी महर्षिकल्पो राजर्षिस्त्रिषु लोकेषु विश्रुतः बलवान् निहतामित्रो मित्रवान् जितेन्द्रियः धनैश्चासञ्चयैश्चान्यैः शक्रवैः श्रवणोपमः यथा मनुर्वह महातेजा लोकस्य परिरक्षिता तथा दशरथो राजा वसन् जगदपालयत् तेन सत्याभिसन्धेना त्रिवर्गामनुतिष्ठिता पालिता सा पुरी श्रेष्ठा इन्द्रेणावमरावती तस्मिन् पुरवरे हृष्टा धर्मात्मानो बहुश्रुताः नरास्तुष्टा धनैः स्वैः स्वैः रब्धा सत्यवादिनः नाल्पसन्निचयः कश्चिदासीत् तस्मिन् पुरोत्तमे कुटुम्बी यो ह्यसिद्धार्थो गवाश्वाधनधान्यवान् कामी वा नाकदर्यो वा नृशंसः पुरुषः कश्चित् द्रष्टुं शक्यमयोध्यायां नाविद्वान्न च नास्तिकः सर्वे नराश्च नार्यश्च धर्मशीलासु संयुताः उदिताः शीलवृत्ताभ्यां महर्षय इवामलाः नाकुण्डली नामकटी नास्रग्वी नाल्पभोगवान् न मृष्टो नानुलिप्ताङ्गो नासुगन्धश्च विद्यते नामृष्टभोजी नादाता नाप्यनङ्कदविष्कधृत् नाहस्ताभरणो वापि दृश्यते नाप्यनात्मवान् नानाहिताग्निर्नायज्वा न क्षुद्रो वा न तस्करः कश्चिदासीदयोध्यायां न चावृत्तो न शङ्करः स्वकर्मनिरता नित्यं ब्राह्मणा विजितेन्द्रियाः दानाध्ययनशीलाश्च संयुताश्च प्रतिग्रहे नास्तिको नानृतको न कश्चिद् बहुश्रुतः नासोयको न चाशक्तो न विद्वान् विद्यते तदा न षडङ्गा विदतत्रास्ति नावृतोत्साहसहस्रतः न दीनक्षिप्तचित्तो वा व्यथितो वापि कश्चिन्नरो व नारी वा न श्रीमन्नाप्यरूपवान् द्रष्टुं शक्यमयोध्यायां नापि राजन्यभक्तिमान् वर्णेष्वग्र्या चतुर्थेषु देवतातिथिपूजकाः कृतघ्नाश्चावदान्याश्च शूरा विक्रमसंयुताः दीर्घायुषो नराः सर्वे धर्मं सत्यं च संश्रिताः सहिता पौत्रपौत्रैश्च नित्यं श्रीभिः पुरोत्तमे क्षत्रं ब्रह्ममुखं चासीद् वैश्याः नक्षत्रमनुव्रताः शूद्रा स्वधर्मनिरता श्रीन्वर्णानुपचारिणः सा तेन क्ष्वाकुदाथेन पुरी सुपरिरक्षिता यथा पुरस्तान्मनुना मानवेन्द्रेण धीमता योधानामग्निकल्पानां पेशलानाममर्षिणां सम्पूर्णाकृतविद्यानां गुहाकेसरिणामिव काम्भोजविषये जातैः बाह्लिकैश्च हयोत्तमैः नदीजैश्च पूर्णा हरिहयोत्तमैः विन्ध्यापर्वतजैर्मत्तैः पूर्णा हैमवतैरपि मदान्वितैरतिबलैर्मातङ्गैः पर्वतोपमैः ऐरावतकुलीनैश्च महापद्मकुलैस्तथा अञ्जनादपि निष्पन्नैः वामनादपि च द्विपैः भद्रैर्मन्त्रैर्मृगैश्चैव भद्रमन्द्रमृगैस्तथा भद्रमन्द्रैर्भद्रमृगैः मृगमन्दैश्च सा पुरी नित्यमत्तैः सदा पूर्णा नागैरचलसन्निभैः सायोजने च द्वे भूयः सत्यनामा प्रकाशते तां पुरीं सा महातेजा राजा दशरथो महान् शशासा शमिता मित्रो नक्षत्राणीव चन्द्रमाः तां सत्यनामां दृढतोरणार्गलां ग्रहैर्विचित्रैरुपशोभितां शिवां पुरीमयोध्यां
नृसहस्रसङ्कुलां शशास वै शक्रसमो महीपतिः तां सत्यनामां दृढतोरणर्गलां गृहैर्विचित्रैरुपशोभितां शिवां पुरीमयोध्यां नृसहस्रसङ्कुलां शशास वै शक्रसमो महीपतिः। ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदि काव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे राजवर्णना नाम षष्ठः सर्गः। अथ सप्तमः सर्गः अमात्यवर्णना। तस्यामात्यागुणैरासन्निक्ष्वाकोऽस्तु महात्मनः मन्त्राज्ञाश्चेङ्गितज्ञाश्च नित्यं प्रियहिते रताः अष्टो बभूवुर्वीरस्य तस्यामात्या यशस्विनः शुचयश्चानुरक्ताश्च राजकृत्येषु नित्यशः दृष्टिर्जयन्तो विजयः सिद्धार्थो ह्यर्थसाधकः अशोको मन्त्रपालश्च सुमन्त्राश्चाष्टमो भवत् ऋत्विजो द्वाविभमतौ ऋत्विजो द्वावभिमितमतौ तस्यास्तां ऋषिसत्तमौ वसिष्ठो वामदेवश्च मन्त्रिणश्च तथा परे सुयज्ञोऽप्यथ जाबालिः काश्यपोऽप्यथ गौतमः मार्कण्डेयस्तु दीर्घायुस्तथा कात्यायनो द्विजः एतैर्ब्रह्मर्षिभिर्नित्यं ऋत्विजस्तस्य पूर्वकाः विद्याविनीता श्रीमन्तः कुशलानि यतेन्द्रियाः परस्परानुरक्ताश्च नीतिमन्तो बहुश्रुताः श्रीमन्तश्च महात्मानः शास्त्रज्ञा दृढविक्रमाः कीर्तिमन्तः प्रणहिता यथा वचनकारिणः तेजक्षमायशः प्राप्ताः स्मितपूर्वाभिभाषिणः क्रोधात् कामार्थहेतोर्वा न ब्रूयुर्नृतं वचः तेषामाविदितं किञ्चित् स्वेषु नास्ति परेषु वा क्रियमाणं कृतं वापि चारेणापि चिकीर्षतं कुशला व्यवहारेषु सौहृदेषु परीक्षिताः प्राप्तकालं यथा दण्डं धारयेयुः स्वतेष्वपि कोशसङ्ग्रहेण युक्ता बलस्य च परिग्रहे अहितं चापि पुरुषं नाहिंस्योरविदूषकं वीराश्च नियतोत्साहा राजशास्त्रमनुव्रताः शुचीनां रक्षितारश्च नित्यं विषयवासिनां ब्रह्मक्षत्रमहिंसन्तस्ते कोशं समयपूरयन् सुतीक्ष्णदण्डः सम्प्रेक्ष्य पुरुषस्य बलाबलं शुचीनामेकबद्धा बुद्धीनां सर्वेषां सम्प्रजानतां नासीत् पुरेव राष्ट्रे वा मृषावादी नरः क्वचित् कच्छिन्नादष्टुस्तत्रासीत् परदाररतो नरः प्रशान्तं सर्वमेवासीत् राष्ट्रं पुरवरं च तत् सुवाससः सुवेशाश्च ते च सर्वे शुचिव्रताः हितार्थश्च नरेन्द्रस्य जाग्रतो नयचक्षुष गुरुर्गुणगृहीताश्च प्रख्याताश्च पराक्रमैः विदेशेष्वपि विज्ञाताः सर्वतो बुद्धिनिश्चयाः अभितो गुणवन्तश्च न चासन् गुणवर्जिताः सन्धिविग्रहतत्त्वज्ञाः प्रकृत्या सम्पदान्विताः मन्त्रस्रां सम्भ्रवरणे शक्ताः श्लक्ष्णाः सूक्ष्मासु बुद्धिषु नीतिशास्त्राविशेषज्ञाः सततं प्रियवादिनः ईदृशैस्तैरमात्यैश्च राजा दशरथो नघः उपपन्नो गुणोपेतैरन्वशा सद्वसुन्धराम् अवेक्षमाणाश्चारेण प्रजाधर्मेण रञ्जयन् प्रजानां पालनं कुर्वन् न धर्मं परिवर्जयन् विश्रुतस्त्रिषु लोकेषु वदान्यः सत्यसङ्गरः स तत्र पुरुषव्याघ्रः शशासा पृथिवीमिमां नध्यागच्छद्विशिष्टं वा तुल्यं वा शत्रुमात्मनः मित्रवान्नतसामन्तः प्रतापाहतकण्टकः स शशासा जगद्राजा दिवं देवपतिर्यथा तैर्मन्त्रिभिर्मन्त्रिः ते नियुक्तैः वृतोऽनुरक्तैः कुशलैः समर्थैः स पार्थिवो दीप्तमपापयुक्तः तेजोमयैर्गोभिरिवोदितोऽर्कः
त्रैमन्त्रिभिर्मन्त्रहिते नियुक्तैः वृतोऽनुरक्तैः कुशलैः समर्थैः सा पार्थिवो दीप्तमवापयुक्तस्तेजोमयैर्गोभिरिवोदितोऽर्कः। ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकां संहितायां बालकाण्डे अमात्यवर्णना नाम सप्तमः सर्गः। अथ अष्टमः सर्गः। सुमन्त्रवाक्यम्। तस्य त्वेवं प्रभावस्य धर्मज्ञस्य महात्मनः सुतार्थं तप्यमानस्यानासीत्वं शकरः सुतः चिन्तयानस्य तस्यैवं बुद्धिरासीन्महात्मनः सुतार्थं वाजिमेधेन किमर्थं न यजाम्यहं स निश्चितां मतिं कृत्वा यष्टव्यामिति बुद्धिमान् मन्त्रिभिः सह धर्मात्मा सर्वैरेव कृतात्मभिः तदा ब्रवीदिदं राजा सुमन्त्रं मन्त्रिसत्तमं शीघ्रमानय मे सर्वान् गुरुस्तां सपुरोहितान्। ततः सुमन्त्रस्वरितं गत्वा त्वरितविक्रमः समानायत् सान् सर्वान् समस्तान् वेदपारगान् सुयज्ञं वामदेवं च जाबालीमथ काश्यपं पुरोहितं वसिष्ठं च ये चान्ये द्विजसत्तमाः तान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा इदं धर्मार्थसहितं श्लक्ष्णं वचनमब्रवीत् मम लालप्यमानस्य पुत्रार्थं नास्ति वै सुखं तदर्थं हयमेधेन यक्ष्यामीति मतिर्मम तदहं यष्टुमिच्छामि शास्त्रदृष्टेन कर्मणा कथं प्राप्स्याम्यहं कामं बुद्धिरत्र विचार्यतां। ततः साध्विति तद्वाक्यं ब्राह्मणाः प्रत्यपूजयन् वसिष्ठः प्रमुखा सर्वे पार्थिवस्य मुखाच्युतं ये ऊजुश्च परमप्रीताः सर्वे दशरथं वचः सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयतां संभारा सम्भ्रियन्तां ते तुरगश्च विमुच्यतान् सर्वथा प्राप्स्यसे पुत्रानभिप्रेतांश पार्थिव यस्य ते धार्मिकी बुद्धिरियं पुत्रार्थमागता। ततस्तुष्टो भवद्राजा श्रुत्वैतद्विजभाषितम् अमात्यांश्चाब्रवीद्राजा हर्षपर्याकुलेक्षणः संभारा सम्भ्रियन्तां मे गुरूणां वचनादिह समर्थाधिष्ठितश्चाश्वः सोपाध्यायो विमुच्यतां सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम् शान्तयश्चापि वर्धन्तां यथा कल्पं यथाविधि शक्यः कर्तुमयं यज्ञः सर्वेणापि महीक्षिता नापराधो भवेत् कष्टो यद्यस्मिन् कृत सत्तमे छिद्रं हि मृगयन्तेऽत्र विद्वांसो ब्रह्म राक्षसाः निहत्य च यज्ञस्य सद्यः कर्ता विनश्यति तद्यथा विधिपूर्वं मे क्रतुरेषु समाप्यते तथा विधानं क्रियतां समर्था करणेष्विह तथेति चाब्रुवान् सर्वे मन्त्रिणः प्रतिपूजिताः पार्थिवेन्द्रस्य तद्वाक्यं यथा ज्ञप्तं निशम्यते तथा द्विजास्ते धर्मज्ञा वर्धयन्तो नृपोत्तमम् अनुज्ञातास्ततः सर्वे पुनर्जग्मुर्यथागतं विसर्जयित्वा तान् विप्रान् सचिवानिदमब्रवीत् ऋत्विग्भिरुपदिष्टोऽयं यथावत् क्रतुरप्यताम् तावद्यूयं च भवथा समर्था करणेष्विवः इत्युक्त्वा नृपशार्दूलः सचिवान् समुपस्थितान् विसर्जयित्वा स्वं वेश्मा प्रविवेशामहाद्युतिः ततः स गत्वा ताः पत्नीर्नरेन्द्रो हृदयप्रियाः उवाचा दीक्षां विशतार्यक्ते यक्ष्येऽहं सुतकारणात् तासां तेनातिकान्तेन वचनेन सुवर्चसा मुखपद्मान्यशोभन्ता पद्मानि वाहिमात्यये तासां तेनातिकान्तेन वचनेन सुवर्चसा मुखपद्मान्यशोभन्ता पद्मानि वाहिमात्यये। ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे सुमन्त्रवाक्यं नाम अष्टमः सर्गः। अथ नवमः सर्गः। ऋष्यशृङ्गोपाख्यानं
एतत् श्रुत्वा रहस्सूतो राजानामिदमब्रवीत् श्रूयतां तत्पुरा वृत्तं पुराणे च मया श्रुतं ऋत्विग्भिरुपदिष्टोऽयं पुरावृत्तो मया श्रुतः सनत्कुमारो भगवान् पूर्वं कथितवान् कथां ऋषीणां सन्निधौ राजं स्तव पुत्रागमं प्रति काश्यपस्य तु पुत्रोऽस्ति विभाण्डक इति श्रुतः ऋष्यशृङ्ग इति ख्यातस्तस्य पुत्रो भविष्यति सवने नित्यसमृद्धो मुनिर्वनचरः सदा नान्यं जानाति विप्रेन्द्रो नित्यं प्रीतेन वर्ततात् द्वैविध्यं ब्रह्मचर्यस्य भविष्यति महात्मनः लोकेषु प्रथितं राजन् विप्रैश्चाकथितं सदा तस्यैवं वर्तमानस्य कालः समभिवर्तत अग्निं शुश्रूषमाणस्य पितरं च यशस्विनम् एतस्मिन्नेव काले तु रोमपादः प्रतापवान् अङ्गेषु प्रथितो राजा भविष्यति महाबलः तस्या व्यतिक्रमराज्ञो भविष्यति सुदारुणा अनावृष्टिसुघोरा वै सर्वभूतभयावह अनावृष्ट्यां तु वृत्तायां राजा दुःखसमन्वितः ब्राह्मणान् श्रुतवृद्धांशा समानीया प्रवक्ष्यति भवन्तः श्रुतधर्माणो लोकचारित्रवेदिनः समादिशन्तु नियमं प्रायश्चित्तं यथा भवेत् इत्युक्तास्ते ततो राज्ञा सर्वे ब्राह्मणसत्तमाः वक्ष्यन्ति ते महीपालं ब्राह्मणा वेदपारगाः विभाण्डकसुतं राजन् सर्वोपायैरिहानया आनाया च महीपालः ऋष्यशृङ्गं सुसत्कृतं प्रयच्छ कन्यां शान्तां वै विधिना सुसमाहितः तेषां तु वचनं श्रुत्वा राजा चिन्तां प्रपत्स्यते केनोपायेन वै शक्यम् इहानेतुं स वीर्यवान् ततो राजा विनिश्चित्य सह मन्त्रिभिरात्मवान् पुरोहितमामात्यांश प्रेषयिष्यति सत्कृतान् ते तु राज्ञो वचः श्रुत्वा वनताननाः न गच्छेमारुषेर्भीता अनुनेष्यन्ति तं नृपं वक्ष्यन्ति चिन्तयित्वा ते तस्योपायांश तत्क्षमान् आनेष्यामो वयं विप्रं न च दोषो भविष्यति एवमङ्गाधिपेनैव गणिकाभिऋषेः सुतः आनीतो वर्षयद्देवः शान्ता चास्मै प्रदीयते ऋष्यशृङ्गस्तु जामाता पुत्रां स्तव विधास्यति सनत्कुमारा कथितम् एतावत् व्याहृतं मया अथ हृष्टो दशरथः सुमन्त्रं प्रत्यभाषत अथर्ष्याशृङ्गस्तान्वितो विस्तरेण तथोच्यताम् अथ हृष्टो दशरथः सुमन्त्रं प्रत्यभाषत यथर्ष्यशृङ्गस्तान्वितो विस्तरेण तथोच्यताम् ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे ऋष्यशृङ्गोपाख्यानं नाम 9मः सर्गः।